Good morning. Good morning, Radhe Radhe. आप लोग सब बने रहिए और सुबह हो चुकी है। देखिए नारायण दुबे आपका मेरे चैनल में स्वागत है। जय श्री राधे। आप लोग देखिए भव्य हवन का आयोजन किया जा रहा है। आप लोग भी इस हवन को देखिए, लाभ उठाइए, इससे श्री राधे अच्छा होगा। श्री राधे रानी आपकी भी पर कृपा करें। आप मेरे चैनल में अवश्य रहिए, मेरे चैनल को अवश्य देखिए। जय श्री राधे, जय श्री राधे। फॉलो अवश्य करें। नमस्ते रत्नमन्यवैरोधे नमः स्वाहा। बाह्यमुदने नमः स्वाहा। जातेरप्रस्वातनोर्घोरापापकाशिनीं मा स्वाहा। हयानस्तमवासन्तमाय गिरिचन्दाविजातसे स्वाहा। जानि गङ्गेरिचन्दास्ते विवर्तितमे गुरुमाय गुंसे स्वाहा। पुरकं जगता स्वाहा। शिवेन पचरत्वा गिरिचाचा वदामसि स्वाहा। हाँ। ॐ हिरण्यवर्धनं सवनरजतस्रजां चन्द्रान्द्रन्नं लक्ष्मीं जाग्रदमावा स्वाहा। समझ आ रहा है, बनाइए। ॐ हिरण्यवर्धनं सवनरजतस्रजां स्वाहा। चन्द्रान्द्रन्नं लक्ष्मीं जाग्रदमावा स्वाहा। तां मावा जातवेदो लक्ष्मीं मन्तवान्नीं स्वाहा। तां मावा जातवेदो लक्ष्मीं स्वाहा। हिरण्यप्राधाराम् अग्राञ्जलन्तें त्रतां तत्त्वन्तें स्वाहा। पद्मेशिरां पद्मणां तामेकध्वयें स्वाहा। ॐ मानव ज्योतिर्युपदामा विद्याबृहस्पतिजन्यमिमां तानात्वारितं जग्नभुं तमिमं ददातु स्वाहा। विश्वे देवाशयमादयन्तामो स्वाहा। पकड़ो तुम्हारे पकड़े यार, हमने ले पकड़ा मना। ॐ गणपतये नमः स्वाहा।